पृथिव्यायां जम्भोद्वीपे भरतवर्षे भरतखण्डे शकाब्धे मेरोर्दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे श्रीकृष्णकावेर्योर्मध्यदेशे उत्तरायणे शिशिरऋतो माघमासे कृपक्षेभ्यां पञ्चम्यायां वासरः वासरौ अस्य श्रीमखिलाण्डकोटिब्रह्माण्डनायकी भगवतो देवदेवोत्तमस्य जगत्कुटुम्बिनः जगत्रक्षणार्थमवतीर्णस्य श्री दुर्गा सहिता श्रीवद्दिकोचमदलिदेव्याः परिपूर्णानुग्रह कृपा कटाक्षसिद्ध्यर्थे अस्य भक्तस्य दमानस्यानां गोत्रोद्भवस्यारोणकमहाऋषिगोत्रोद्भवस्यां प्रकाशनामधेयस्यां कवितानाम्नीं भुवनेश्वरनामधेयस्यां सह कुटुम्बानां सह बान्धवानां तेन सहस्रधारेण पापमान्यपुनन्दमां प्राजापते इंद्रस्वनेति सहमापनास्यावरणस्वनेच्या यमो राजा अप्रमणा विपणतमा जातवेधा मूर्जयन्त्या पुनातो कलशाराधनं च कलशोपरि हस्तनिधाय कलशस्य मूले विष्णुः कण्ठे रुद्रसमासदः मूले तत्र स्थितो ब्रह्ममध्ये मातृना षडाक्षोपसागरः सर्वे सप्तद्वीपावसुन्धरा ऋग्वेदो यजुर्वेदो सामवेदो हधर्वणः अङ्गैस्तहिता सर्वे कलशामुसमासिताः ओमा कलशे एषधापति पवित्रे परशिष्यते उद्धैर्यग्नेषु वर्धते आपो वायुदकं सर्वं विश्वाभूतान्याप प्राणावाप पशव आपो अन्नमापमृतमाप सम्राडापो विराडापस्वराडापचिन्तागुस्यापो ज्योतिगुस्यापो यजुगुस्याप सत्यमाप सर्वा देवतापो भोर्भुवस्वराप ओम इल्लल्लो ओम रायंడి गंगे चमने चैव कृष्णा गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु अयं पूजा द्रव्याणि दैवमात्मानं सर्वं सम्प्रोक्ष्यामि अन्निटि మీద నీకు చల్ల सुची गोहव्यामलदस्सुचे नागं जगं हिरवद्वरगं सुचे विहारतेन सत्यसापायं सुचे जन्मनासुचे पापका अग्निसुचे व्रतमासुचे विप्रासुचे कवि आंगतो विवाम्य स्मरे पुंडरीकाक्षं सबाह्याभ्यञ्जनश्रुतिः मूर्सालु पुंडरीकाक्षाय नमः श्री महागणाधिपतये नमः हस्तयो अर्घ्यं समर्पयामि पादयो पाद्यं समर्पयामि मुखे आचमनीयं समर्पयामि उपचारकेन स्नानं समर्पयामि ओम आपोहिष्ठामयो भुवस्तानवूर्जे तदाचन महेरनाय चक्षसे योग शिवतस्य भार्यते नमः उषतीरिव मातरः वस्त्र उपवीतार्थमक्षदान् समर्पयामि दिव्यश्री चन्दनं समर्पयामि गन्धमो पस्पु कुङ्कुम श्रीगन्धान् धारयामि गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्गरविशनीं ईश्वरेकं सर्वभूतानां तामिहोपह्वये श्रियं श्रीगन्धान् धारयामि हरिद्राचूर्णं समर्पयामि कुङ्कुमविलेपनं समर्पयामि अथ पुष्पैः पूजयामि आयने देवरायने रूपारोहं पुष्पिने हताश्च पुण्डरीकानि समुद्रस्य ग्रहायिमे पुष्पैः पूजयामि ओम सुमुखाय नमः एकदन्ताय नमः पन्नाय नमः हेरम्बाय नमः स्कन्दपूर्वजाय नमः सर्वसिद्धिप्रदायकाय नमः श्रीमहागणाधिपतये नमः नानाविधपरिमलपत्रपुष्पाक्षतानि समर्पयामि धूपमाग्रापयामि ईश्वररमदाय तापरुग्नि पतिगुं संग्रामदीनामातन्नामात्मदेवाः रूपमाग्रापयामि प्रत्यक्षदीपं दर्शयामि अమ్మవారి దీపాన్ని కోసం నమస్కారం చేసుకోండి నైవేద్యం సమర్పయామి నీవు చల్లేసి ఆ గణపతికి అలా చేయి చూపిస్తుంది ఓం భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్ सत्यं दर्देन परिचिन्त्यामृतमस्तुमृतमस्यमृतविधानमसि मध्य पानीयं तरापोष्णमस्तो वृक्षाणां पादवृक्षाणां समर्पयामि ताम्बूलार्थे अक्षतां कर्पूरादिमङ्गलनीराजनदीपं दर्शयामि प्रार्थनापूर्वकनमस्कारान् समर्पयामि प्रवेशेन तदा सङ्ग्रामे सर्वकार्येषु
విఘ్నస్తస్య న జాయతే. శ్రీ మహాగణాధిపతయే నమః. చెప్పండి. వక్రతుండ మహాకాయ కోటి సూర్య సమప్రభ నిర్విఘ్నం కురు మే దేవ సర్వ కార్యేషు సర్వదా. అక్షంతలు వేసి నమస్కారం చేసుకో. ప్రార్థన పూర్వక నమస్కారాన్ సమర్పయామి. ఇక్కడ ఉన్నటువంటి అక్షంతులుగా శోభనార్థే క్షేమాయ పునరాగమనాయ చ శ్రీ మహాగణాధిపతి దేవత యథాస్థాన ప్రతిష్టాపయామి. దేవాస్థాన ధర్మాన్ని ప్రథమాన్యా సందేహనాకం మహిమానస్య దంతే మిత్రపూర్వే సాధ్యా సంతి దేవాః. సమర్పయామి. ఓం వాసోపన్నో సయోజకాయో సమానం వృక్షం పరీషస్వజాతే తయోరంజ పిప్పారం స్వాద్భత్య స్వందన్యో అమితాకశీతి. ఉపచారికేన స్నానం సమర్పయామి. ఓం स्वसमेतुते विश्वदस्वाम वृष्णियं भवावाचस्य संगते. श्री दुर्गावरदेव्यै नमः. श्रीमद्दिपोचम्मदेव्यै नमः. क्षीरेण स्नपयामि. ॐ आपोनिष्ठामयो भुवस्तानमूर्धे तदाचनामहेरनाय रिक्ष्यते यो शिवतमोरतस्तस्य बाधयते नरः. स्वाम वृष्णियं भवावाचस्य संगते. श्री दुर्गावरदेव्यै नमः. श्रीमद्दिपोचम्मदेव्यै नमः. क्षीरेण स्नपयस्वस्य वागिनः सुरविनोकागलत्राणः विपुंसितारिषद. श्री दुर्गादेव्यै नमः. श्रीमद्दिपोचम्मदेव्यै नमः. रत्नेन स्नपयामि. रचेतेजसीदेव वत्सवितोत्तुना वच्चिद्रेण पवित्रेण कसो सूर्यस्य रश्मिभिः. श्री दुर्गादेव्यै पोचम्मदेव्यै नमः. आज्येन स्नपयामि. हृदयदे मधुक्षयन्ति सिन्धवः माध्वीः सन्तौषधीः मधुनक्तामुतोषधी मधुमात्पार्थिवगुं रजः मधुद्योरस्तनः पिता मधुमान्न वनस्पति मधुमागम् अस्तु सूर्यः माध्वीर्गावो नः. श्री दुर्गादेव्यै नमः. श्रीमद्दिपोचम्मदेव्यै नमः. मधुना स्नपयामि. जन्मने स्वादर्मित्राय सुहावीतु नाम्ने स्वादर्मित्राय वरुणाय वायवे बृहस्पते मधुमागम् अधाभ्यः. ष्ठामयोगमस्तानमूर्ध्वे तदानः मन्दिरनाय दिक्यते यो शिवनमोरमस्तस्य वाप्यते नः. जगतीर्वमातरः रामणवीर्यापरावस्मार्याक्षिणपुष्टिनी वनस्पति प्रचोदास्तानो मन्यैव पुष्मसः तलोदकेन स्नपयामि. जगदम्भ विश्वपालिनी माता की सोममरातीयतो निदहाति वेदः तनः परिषदति दुर्गानि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तवसां ज्वलन्ति वैरोचनीं कर्मबले दुष्टान् दुर्गान् देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः. अग्ने त्वं पारयानव्य अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा
ओष्ट पृथ्वी बहुलान उर्वी भवतो कायतनयाय संयोः विश्वानि नो एकं भवेम परमासदस्तादोसनः परिषदति दुर्गानि विश्वा नावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसां ज्वलन्तीं वैरोचनीं कर्मफले दुष्टां बुद्धां देवीं शरणमहं विदुर्गानि विश्वाः भूश्च पृथ्वी बहुलान उर्वे भवतो कायतनयाय संयोः विश्वानि नो दुर्गः जातवेदस्मिन्दुर्ननावादुरितादिवर्षि अग्ने अग्निमन्मनसा गुणो नास्माकं भवत्यभिददातनूना प्रदानाजिनकुं सहमानमग्रमुक्तिकुं देवा परमासंनाथो वैष्णवि लोक इममादयन्तां कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् महादेव्यै च विद्महे यत्र योगेश्वर कृष्णो यत्र भागवतः एवं प्रवेशेन अस्यां शुभदिनौ अस्य श्रीमन्नारायणी भगवतो देवदेवो तमस्यात् कुटुम्बिनः जगद्रक्षणागमदेवस्य श्रीमहासरस्वती देवता विभूनाथः कृपाकरः विद्यते अस्य भक्तश्रीमानस्यां गोत्रोद्भवस्यां ब्रह्मर्षिगोत्रोद्भवस्य प्रकाशमदेस्य विदानाम्नीं भुवनेश्वरेस्यां भरद्वाजगोत्रोद्भवस्यां प्रशान्तनामदेस्यां अश्विनीनाम्नीं सह कुटुम्बानां ओम श्री महासरस्वतीदेव्यै नमः। या मुंदे दोषाः तवराया शुक्रवस्तान्विता या वीणां वरदण्डनामिलकला या श्वेतपद्मसना या ब्रह्माच्युतशङ्करप्रभृतिभिः सदा देवी सदा पूजिता सा मां पातु सरस्वती भगवती शेषजाड्यापः। ओम श्री सरस्वतीदेव्यै नमः। ध्यायामि ध्यान समर्पयामि नमः। ओम पद्मनिलयाय नमः। ओम पद्माक्षी नमः। ओम पद्मवक्त्राय नमः। ओम शिवज्ञाय नमः। ओम पुस्तकालये नमः। ओम ज्ञानमुद्राय नमः। ओम प्रभाय नमः। ओम पराय नमः। ओम कामरूपाय नमः। ओम महाविद्याय नमः। ओम महापापनाशनाय नमः। ओम महाश्रयाय नमः। ओम महालिंगे नमः। ओम महाभोगाय नमः। ओम महाबुधाय नमः। ओम महाभागाय नमः। ओम महोत्साहाय नमः। ओम विद्यांगाय नमः। ओम सुरवन्दिताय नमः। ओम महाकाल्ये नमः। ओम महोदयाय नमः। ओम दिव्यांगाय नमः। ओम सुरवन्दिताय नमः। ओम महापाठाय नमः। ओम महाकालाय नमः। ओम महाकुशाय नमः। ओम पीताय नमः। ओम विमलाय नमः। ओम विश्वाय नमः। ओम विद्युत्मलाय नमः। ओम वैष्णव्ये नमः। ओम क्षेत्रयाय नमः। ओम क्षेत्रवदनाय नमः। ओम क्षेत्रलेखविभूषिताय नमः। ओम सावित्रे नमः।
ओम सुरासयाय नमः ओम देव्यै नमः ओम दिव्यालंकारभूषिताय नमः ओम वासाय नमः ओम इंद्राय नमः ओम महाभद्राय नमः ओम महाबलाय नमः ओम सोदराय नमः ओम भारत्यै नमः ओम धामाय नमः ओम गोविंदाय नमः ओम गोमत्यै नमः ओम शिवाय नमः ओम जटिलाय नमः ओम विद्यावासिन्ये नमः ओम विद्याचल विराजिताय नमः ओम शंकराय नमः ओम वैष्णव्ये नमः ओम ब्राह्मणे नमः ओम ब्रह्मज्ञान सदाय नमः ओम सौभाग्ये नमः ओम सुधामूर्तये नमः ओम सुभद्राय नमः ओम सुरभूषिताय नमः ओम सुवासिन्ये नमः ओम सुनासनाय नमः ओम विनिद्राय नमः ओम पद्मलोचनाय नमः ओम विद्यारूपाय नमः ओम विशालाक्षे नमः ओम ब्रह्मदाय नमः ओम महाबलाय नमः ओम त्रैमूर्तये नमः ओम त्रिकालज्ञाय नमः ओम त्रिगुणाय नमः ओम शास्त्ररूपिण्ये नमः ओम सिंहासनधराय नमः ओम शिवदाय नमः ओम सरस्वत्याय नमः ओम रत्नवेदयन्त्रे नमः ओम चामुण्डाय नमः ओम अंबिकाय नमः ओम तथायत्याय नमः ओम धूम्रलोचनमण्डलाय नमः ओम सर्वदेवसुताय नमः ओम सौम्याय नमः ओम सुरासनमस्कृताय नमः ओम कराधारात्रे नमः ओम कराधाराय नमः ओम रूपसौभाग्यदायिने नमः ओम वाग्देव्यै नमः ओम वारुहाय नमः ओम वाराह्यै नमः ओम कालिदासनाय नमः ओम चित्रांगदाय नमः ओम चित्रांगदाय नमः ओम चित्रमाला विभूषणाय नमः ओम कांताय नमः ओम कामप्रदाय नमः ओम वध्याय नमः ओम विद्यादानसुमोदिताय नमः ओम श्रीगणाय नमः ओम नीलभुजाय नमः ओम चतुर्वर्गफलप्रदाय नमः ओम चतुरासनसाम्राज्याय नमः ओम रक्तवज्राय नमः ओम निरञ्जनाय नमः ओम हंसनाय नमः ओम निरञ्जनाय नमः ओम ब्रह्मविष्णु शिवात्मकाय नमः ओम श्री महासरस्वत्यै नमः नानाविध